अन्तरधिकरणम् इति। अंतर उपपत्तेः अत्र पूर्वं अन्तस्तद्धर्मोपदेशात् इति आसीत्, अतः अन्तस्तद्धर्माधिकरणम् इति तत्र व्यवहारः क्रियते। तर्हि इदमपि तथैव वक्तव्यं स्यात् पुनः। अतः अन्तरः इति शब्दः अस्ति सूत्रे, अन्तरः उपपत्तेः। अस्तु, य एषोक्षिणि पुरुषो दृश्यते एष आत्मेति होवाच एतदमृतमभयम् एतद्ब्रह्मेति यद्यप्यस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एव गच्छति इत्यादि श्रूयते इति। अत्र इयम् उपकोसलविद्या इति उच्यते। उपकोसलविद्या इति उच्यते। छान्दोग्ये चतुर्थाध्याये वर्तते इदं प्रकरणं। तत्र उपकोसलः इति कश्चन आख्यायिकायाम् आगच्छति। तस्मै उपदिष्टा इयं विद्या, उपकोसलस्य कृते उपदिष्टा इयं विद्या इति उपकोसलस्य विद्या उपकोसलविद्या इति उच्यते। विद्या इति उपासनम्। अत्र इदं विधायकवाक्यं य एषोक्षिणि पुरुषो दृश्यते एष आत्मेति होवाच एतदमृतम् अभयम् एतद्ब्रह्मेति यद्यप्यस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एव गच्छति इत्यादि श्रूयते। अत्र प्रकरणं पठनीयं, नूतनमस्ति अस्माकम्, अतः पठनीयं। किञ्चित् अग्रे गत्वा पठामि। इदानीं विचारे प्रविशामः साक्षात्। तत्र संशयः, किमयं प्रतिबिम्बात्मा अक्ष्यधिकरणः निर्दिश्यते अथवा विज्ञानात्मा उत देवतात्मा इन्द्रियस्य अधिष्ठाता अथवा परमेश्वरः इति। चत्वारः कल्पाः संशये। प्रतिबिम्बात्मा नाम प्रतिबिम्बम् इत्येव। किमस्ति, य एषो अक्षिणि पुरुषो दृश्यते इत्यस्ति। तत्र प्रतिबिम्बस्यैव ग्रहणं कर्तव्यम्। अक्षिणि पुरुषो दृश्यते। अक्षिणि इत्युक्ते चक्षुर्गोलके यदा कश्चित् पुरतः उपविशति तस्य प्रतिबिम्बः दृश्यते खलु। मध्ये कृष्णताराग्रम इति मास्तु, तत्र कृष्णगोळे कृष्णभागे किं दृश्यते, कश्चित् प्रतिबिम्बः द्रष्टुं शक्यते। यदा कश्चित् पुरतः उपविशति तदा प्रतिबिम्बः द्रष्टुं शक्यते इत्यभिप्रायेण य एषो अक्षिणि पुरुषो दृश्यते। पुरुषः कश्चित् पुरतः उपविष्टश्च तस्य प्रतिबिम्बः द्रष्टुं शक्यते। पुरतः उपविष्टे पुरुषे स्वस्य प्रतिबिम्बः द्रष्टुं शक्यते, तदपि भवति। पुरतः उपविष्टस्य पुरुषस्य अक्षिणि स्वस्यैव प्रतिबिम्बः द्रष्टुं शक्यते, तदेव उपास्यम् अत्र इति कश्चित् पूर्वपक्षी वदति। परन्तु अयमेव अत्र पूर्वपक्षः मुख्यः इति व्याख्याकारैः सर्वैः उक्तं। किमर्थं नाम अत्र वस्तुगत्या अत्र पूर्वपक्षः दुर्बलः इव जातः तस्मिन् अधिकरणे। तत् कथमिति अग्रे वदामि। अन्ततो गत्वा व्याख्याकारैः सर्वैः किम् अभिप्रेतम् इत्युक्ते, अत्र प्रतिबिम्बात्मा इति पक्षः मुख्यः स्वीकर्तव्यः। पूर्वपक्षे त्रयः कल्पाः उच्यन्ते। प्रतिबिम्बात्मा अथवा जीवात्मा। प्रतिबिम्बात्मा नाम प्रतिबिम्बस्वरूपम् इत्यर्थः। अक्षिणि दृश्यमानं प्रतिबिम्बम् उपास्यत्वेन अत्र विवक्षितमस्ति इत्येव पूर्वपक्षः मुख्यः अत्र कर्तव्यः। तत् प्रतिबिम्बस्वरूपम् इति आत्मशब्दः अत्र अस्ति इति कृत्वा प्रतिबिम्बात्मा इति उच्यते, स्वरूपपरं स्वीकृत्य। य एषो अक्षिणि पुरुषो दृश्यते एष आत्मा इत्यस्ति, तत् स्वरूपपरम् आत्मपदम् इति स्वीकृत्य योजनीयं। तर्हि प्रतिबिम्बात्मा कश्चन अत्र चक्षुषि दृश्यमानः भवति, सर्वैः दृश्यमानः भवति, स एव अत्र उपास्यः
इति कल्पयितुं शक्यते इति एकः पूर्वपक्षी। अन्यः वदति जीवात्मा इति, अन्यः वदति चक्षुषः अधिष्ठातृदेवता इति। एवं त्रिधा पूर्वपक्षः। परमात्मा इति सिद्धान्तः। एवं रीत्या अधिकरणस्य गतिरस्ति। अत्र प्रतिबिम्बपक्षः अत्र विशेषेण अस्मिन् अधिकरणे पूर्वपक्षिणा उपस्थाप्यते इति कृत्वा एव अस्य अधिकरणस्य कश्चन विशेषः वक्तव्यः। अन्यश्च अग्रे कश्चन विशेषः अस्ति, अन्यथा सामान्यतः अस्मिन् अधिकरणे कोऽपि विशेषो नास्ति इत्येव स्यात्। किमर्थं वदामि इत्युक्ते इदं पश्यतु, पूर्वम् एतत् सदृशमेव अन्तरधिकरणं समाप्तम्। अन्तरधिकरणम् इति अस्माभिः पठितम् अन्तस्तद्धर्मोपदेशात्। तत्रापि एवमेव आसीत्, नासीद् वा? एवमेव आसीत्। अन्तरादित्ये हिरण्मयः पुरुषो दृश्यते। अत्रापि अन्तरक्षिणि पुरुषो दृश्यते इति एवमेव वाक्यमासीत्। तत्र विचारः कृतः अस्माभिः, परन्तु तत्र विचारकरणकाले प्रतिबिम्बः इति एकः पूर्वपक्षः न स्पृष्टः, नैव आसीत्। किमर्थं न आसीत्? तत्रापि इदं सम्भाव्यते किल, अक्षिणि दृश्यते प्रतिबिम्बः इति किमर्थं सः पक्षः तत्र न आशङ्कितः इत्यस्य उत्तरं वक्तव्यं। तत्र एवं समाधानमुच्यते, तत्र एकस्यैव उपासनस्य प्रयोगद्वयम् इति आसीत्। एकमेव उपासनं, तर्हि उपासनम् एकम् इति वक्तव्यं चेत् उपास्यम् एकम् इति वक्तव्यम्, उपास्यम् एकम् इति वक्तव्यम्, अन्यथा उपासनस्य एकत्वं निरूपयितुं न शक्येत। तर्हि तच्च उपास्यं प्रयोगद्वयेपि एकम् इति यदि वक्तव्यं तर्हि तत्र प्रतिबिम्बात्मा इति पक्षः न सम्भवति। किमर्थम्? अन्तरादित्ये इत्यपि अस्ति, आदित्ये कोऽपि प्रतिबिम्बो न दृश्यते। अक्षिणी इत्यत्र योजयितुं शक्यते प्रतिबिम्बः, परन्तु प्रतिबिम्बस्य उपास्यत्वे येषु अन्तरादित्ये हिरण्मयपुरुषो दृश्यते इति तु न शक्यते। एकं कारणं। तत्रापि यदि प्रतिबिम्बः स्यात् इति उच्यते तर्हि प्रतिबिम्बयोः भिन्नत्वात् उपास्यस्य तत्र न दृश्यते इत्युक्ते प्रतिबिम्बपक्षः तत्र पुरस्फूर्तिको नास्ति। कारणद्वयम् उच्यते मया। एकं तु आदित्ये कस्यचित् प्रतिबिम्बो वर्तते, प्रतिबिम्बो दृश्यते इत्यत्र किमपि प्रमाणं नास्ति। आदित्ये कस्यचित् प्रतिबिम्बो भवति इत्यत्र किमपि प्रमाणं नास्ति। चक्षुषि प्रतिबिम्बो भवति इति तु प्रत्यक्षप्रमाणं वर्तते। एकं कारणम्। अपरं कारणं, पुरुषस्य विशेषणानि तत्र श्रूयन्ते। हिरण्मयपुरुषो दृश्यते इति ज्ञायते खलु। तर्हि स एव हिरण्मयपुरुषः, तस्य यद् रूपं तदेव अस्य रूपम् इत्यपि उच्यते चक्षुषि दृश्यमानस्य पुरुषस्य। तर्हि इदानीं सामान्यप्रतिबिम्बः अत्र ग्रहीतुमेव न शक्यते। हिरण्मयपुरुषप्रतिबिम्बः इत्युक्ते तत् प्रत्यक्षलोकसिद्धं नास्ति। तस्मादेव तस्मिन् वाक्ये अयं पक्षः न आदृतः, इयं कोटिः नासीत् इति अवगन्तव्यम्। अत्र तु तादृशविशेषणानि न सन्ति। हिरण्मयपुरुषो दृश्यते इति नास्ति, येषु अन्तरक्षिणि पुरुषो दृश्यते इत्येव अस्ति। तर्हि अस्माभिः प्रत्यक्ष दृष्टमादाय इदं वाक्यं योजयितुं शक्यते इति मन्यते पूर्वपक्षी। उपास्यस्य एकत्वं प्रतिपादयितुं यत्नः कृतः तन्न सङ्गच्छते इति वक्तव्यं। कुत्र? इदानीं तत्र प्रतिबिम्बघटितः पूर्वपक्षः नास्ति। तत्र एकत्वं नास्ति इति वक्तव्यम्। उपास्यम् एकमेव, तत्र उपास्यम् एकमेव। भवता किमुच्यते? तत्र उपास्यम् एकमेव, अक्षिणी आदित्ये च एकमेव। प्रतिबिम्बवादः स्वीक्रियते तर्हि उपास्यस्य भेदः स्यात्। सत्यं, तदेव मया उक्तम्। इदानीं प्रतिबिम्बः उपास्यः इत्युच्यमाने तत्र न वक्तुं शक्यते इत्येव। तत्र यद् दृश्यते तदेव अत्र दृश्यते इति वदति। अन्तरादित्ये यः दृश्यते यादृशं रूपं तादृशरूपविशिष्ट एव अत्रापि च अक्षिणी इति उच्यते। तर्हि प्रतिबिम्बः इति न घटते। भेदः अपि सम्भवति। एवं तत्र दृश्यते इत्यत्रापि प्रमाणं नास्ति।
सत्यं तदेव हिरण्मयत्वादिकम् अत्र चक्षु न शक्यते हिरण्मयपुरुषो दृश्यते इत्युक्ते अपि च तत्र दृश्यते इत्यस्य सामान्यतः श्रुतौ दृश्यते इत्येव उक्तं तत्र सङ्कोचकर्तव्यः आपतितः किम् अस्माभिः दृश्यते वा अन्तरादित्ये हिरण्मयपुरुषः दृश्यते वा न दृश्यते तर्हि किं कर्तव्यम् उपासकैः दृश्यते उपासकैः साक्षात्क्रियते इत्येवं दृश्यते इत्यस्य किञ्चित् सङ्कोचं कृत्वा उपासकैः साक्षात्क्रियते इति वक्तव्यम् अथवा सार्वजनीनरूपेण वक्तव्यं चेत् शास्त्रेण अवगम्यते इत्यभिप्रायेण दृश्यते इति व्याख्येयं भवति एवञ्च किञ्चित् सङ्कोचं कृत्वा तत्र श्रुत्यर्थः निर्णेतव्यः आपतितः तथैव अत्र तु तथा मास्तु अत्र तु य एषोऽन्तरिक्षिणी पुरुषो दृश्यते इति किल उच्यते सर्वैः दृश्यते सार्वजनीनं दर्शनमिदम् इति वर्णयितुं शक्यते यदि प्रतिबिम्बस्य उपास्यत्वम् उच्यते इदं च प्रतिबिम्बं सर्वैः दृश्यते सर्वैरपि दृश्यते इति कृत्वा य एषो अक्षिणी पुरुषो दृश्यते इति वाक्यम् आरम्भे विद्यमानम् अंशं मुख्यं स्वीकृत्य प्रतिबिम्बात्मा एव अत्र उपास्यः इत्येवं पूर्वपक्षः मुख्यपूर्वपक्षः कर्तव्यः इति वदन्ति तथा च इदम् उपक्रमे एव अब्रह्मलिङ्गम् अस्ति इति कृत्वा इदमपि अस्पष्टब्रह्मलिङ्गकं वाक्यम् इत्यपि योजयितुं शक्यते इदानीं भाष्यं पठामः किमयं प्रतिबिम्बात्मा अक्षधिकरणः निर्दिश्यते अथवा विज्ञानात्मा उत देवतात्मा इन्द्रियस्य अधिष्ठाता अथवा ईश्वरः इति किं तावत् प्राप्तं छायात्मा पुरुषप्रतिरूपः इति पुरुषस्य प्रतिबिम्बः छायात्मा छायारूपः इति कुतः तस्य दृश्यमानत्वप्रसिद्धेः सर्वैः दृश्यमानत्वं प्रसिद्धम् इति य एषो अक्षिणीपुरुषो दृश्यते इति च प्रसिद्धवदुपदेशात् लोकप्रसिद्धं किमपि उपदिश्यते इति खलु वाक्यात् प्रतीयते अथवा द्वितीयपक्षः विज्ञानात्मनो वा अयं निर्देशः इति उक्तं विज्ञानात्मा नाम जीवः तर्हि विज्ञानात्मा जीवः अत्र उपास्यः इति पक्षः कथं योजनीयः इत्युक्ते वदति स हि चक्षुषा रूपं पश्यश्चक्षुषि सन्निहितो भवति इति विज्ञानात्मा चक्षुषि दृश्यते इत्यस्य दृश्यते इत्यर्थः नास्ति सन्निहितो भवति इति रूपेण व्याख्यानं कर्तव्यं जीवः कथं सन्निहितो भवति पश्यश्चक्षुः शृण्वन् श्रोत्रं मन्वानो मनः इत्यादि श्रुतिरस्ति पश्यश्चक्षुः शृण्वन् श्रोत्रं यदा अहं पश्यामि तदा चक्षुरिन्द्रियतादात्म्याध्यासवान् भवामि अतएव खलु इन्द्रियम् आत्मा इति कश्चन पक्षः आत्मा कः इति विचारे शरीरमात्मा इन्द्रियमात्मा इति वदन्ति किल इन्द्रियमात्मा इति वदतां तत्र पक्षः कथम् उपपादनीयः इत्युक्ते यदा इन्द्रियेण अहं पश्यामि तदा इन्द्रियमेव इन्द्रिये तादात्म्याध्यासं वशादेव अहं पश्यामि इति व्यवहारः शरीरेन्द्रियादिषु अध्यासभाष्येपि अस्ति पश्यामि इत्यादि व्यवहारः इति वर्तते तर्हि इन्द्रिये सन्निहितः अहम् इन्द्रियेण तादात्म्याध्यासं प्राप्नोमि अतः यदा चक्षुषा दृश्यते तदा अहं नाम जीवात्मा चक्षुषि सन्निहितो भवामि इति कृत्वा चक्षुषि सन्निहितत्वाभिप्रायेण चक्षुषि दृश्यते इति व्यवहारः उपपादयितुं शक्यते आत्मशब्दश्च अस्मिन् पक्षे अनुकूलो भवति अस्मिन् पक्षे आत्मा इति पदं चेतनपरतया योजयितुं शक्यते इति कश्चन विशेषः अस्ति आदित्यपुरुषो वा चक्षुषः अनुग्राहकः प्रतीयते चक्षुषः अनुग्राहकः आदित्याभिमानिनी देवता सः वा अत्र गृह्यताम् तत् कथम् इत्युक्ते सोपि चक्षुषि दृश्यते इत्युक्ते यद्यपि दृश्यते इति मुख्यार्थो नास्ति परन्तु सः चक्षुषि सन्निहितोपि न भवति स्वरूपेण सन्निहितो न भवति
परन्तु चक्षुषः नियामको भवति, अनुग्राहकः। अभिमानिदेवता चक्षुरिन्द्रियगोलकं प्रविश्य तिष्ठति इति नास्ति। सः स्वस्थाने तिष्ठन्ती देवता अनुग्रहं करोति। तथापि अनुग्राह्यत्वेन सन्निहितः चक्षुरिन्द्रियम् अनुग्राह्यं तेन नास्ति। आध्यासिकतादात्म्यादिकं नास्ति, तदपि नास्ति। मया इदम् अनुग्राह्यम् इति तस्य भवेदिति कृत्वा आदित्यपुरुषः चक्षुषः अनुग्राहकः, सः दृश्यते इति इदानीं श्रुत्या व्यवह्रियते। एवं योजयितुं शक्यते। रश्मिभिरेषः अस्मिन् प्रतिष्ठितः इति श्रुतेः। आदित्याभिमानिनी देवता चक्षुषि कथं प्रतिष्ठितः इत्युक्ते रश्मिभिः, स्वकीयरश्मिद्वारा प्रतिष्ठितः इत्येवं श्रुतिरस्ति। अमृतत्वादीनाञ्च देवतात्मन्यपि कथञ्चित् सम्भवः वर्तते। देवतात्मा इति पक्षे इतोपि कश्चित् विशेषः आत्मा इत्यपि योजयितुं शक्यते चेतनत्वात्। अमृतत्वम् इत्यपि अस्मिन् इति कुत्र अस्ति? अस्मिन् चक्षुषि तदेव, तर्हि देवतात्मा इति सम्भवति। आदित्याभिमानिनी देवता तदेव। अमृतत्वादीनाञ्च देवतात्मन्यपि कथञ्चित् सम्भवात् इति। न ईश्वरः, परमेश्वरस्तु अत्र न ग्राह्यः। स्थानविशेषनिर्देशात् स्थानविशेषः निर्दिश्यते, तस्मात् कारणात् एतावता पूर्वपक्षः समापितः। इदं श्रुत्वा अस्माकम् इदानीं नूतनं किमपि न प्रतीयते। परमात्मनः उपासनार्थं स्थानविशेषः निर्दिश्यते इति कतिवारं वक्तव्यं? बहुवारम् उक्तमेव। इदानीमपि तदेव वक्ष्यति। अत्रापि सिद्धान्तं कर्तुं तत्र स्थानादिव्यपदेशाच्च इति अग्रिमं सूत्रं वर्तते एव। तस्मात् समाधानं तु प्रसिद्धं तदेव। पूर्वपक्षिणां परमेश्वरपक्षस्य निराकरणयुक्तिरपि प्रसिद्धा सा एव इति कृत्वा अस्मिन् अधिकरणे अनया दृष्ट्या कोऽपि विशेषः वक्तुं न शक्यते इत्येव। अग्रे कश्चन विशेषः भविष्यति, तदा अनन्तरं वदामि। इदानीम् एवमेव गच्छामः। स्थानविशेषनिर्देशात् एवञ्च तावदेव इदानीं पूर्वपक्षिणां स्थानविशेषनिर्देशस्तु सतिसम्भवे परमात्मनः मास्तु, कथमपि न शक्यते इति न। बहुदुक्तरीत्या उपासनार्थं स्थानविशेषनिर्देशः सम्भवति इति वयं जानीमः। अथापि उपक्रमे वर्तते खलु अक्षिणीपुरुषो दृश्यते इति, तस्य मुख्यार्थ लोभात् प्रतिबिम्बात्मा इति पक्षे एव मुख्यं स्वीकृत्य योजयामः इति व्याख्याकाराः सर्वे वदन्ति। परन्तु भाष्यकारैस्तु सः आद्यपक्षत्वेन उक्तः, तदुपरि इतोपि किञ्चित् स्वारस्यं मत्वा इव जीवपक्षः उक्तः, ततोपि किञ्चित् स्वारस्यं स्वीकृत्य इव देवतात्मपक्षः उक्तः इति भाष्यं दृष्ट्वा तथा प्रतीयते। पाठक्रमोपि तथा अस्ति। तथापि व्याख्याकाराः प्रतिबिम्बात्मपक्षं मुख्यं योजयन्ति। न्यायरक्षामणोपि तथैव अस्ति। ते किम् आलोचयन्ति इत्युक्ते, यद्यपि भाष्यकारैः अनेन क्रमेण लिखितं तथापि हिरण्मय इति न, चक्षुषि पुरुषो दृश्यते इति तु तस्य मुख्यार्थं परित्यज्यैव उपक्रमे विद्यमानस्य अंशस्य मुख्यार्थं परित्यज्यैव द्वितीयस्तृतीयश्च पक्षः उक्तः। अतः तदपेक्षया प्रतिबिम्बात्मपक्ष एव श्रेयान्। मुख्यपूर्वपक्षः स एव भवतु। एतेन अन्तरधिकरणे विद्यमानविचारापेक्षया वैलक्षण्यम् अत्र पूर्वपक्षे लभ्यते इति च अस्ति। एवं प्राप्ते ब्रूमः परमेश्वरः एव अक्षिण्यभ्यन्तरः पुरुषः इह उपदिष्टः इति। कस्मात् उपपत्तेः उपपद्यते हि परमेश्वरे गुणजातम् इह उपदिश्यमानम् आत्मत्वं तावत् मुख्यया वृत्त्या परमेश्वरे उपपद्यते, स आत्मा तत्त्वमसि इति श्रुतेः। अत्र एष आत्मा इत्यस्ति। आत्मा इति जीवब्रह्म ऐक्याभिप्रायेणापि योजयितुं शक्यते इति उक्तं। केवलं चेतनः इत्येवम् एतावन्मात्रं न। तत्त्वमसि इति श्रुतेः आत्मा आत्मत्वं युज्यते परमेश्वरस्यापि।
प्रतिबिम्बस्य चेतनपरम् आत्मपदं न युज्यते। अमृतत्व अभयत्वे च तस्मिन् असकृत् श्रुतौ श्रूयेते नास्ति। बहुवारं भवताम् अयं भ्रमः वर्तते। पूर्वमपि पृष्टमिदं तत् स्वरूपपरं न। चेतनपरमेव। अमृतत्व अभयत्वे च तस्मिन् असकृत् श्रुतौ श्रूयेते। परमात्मनि अमृतत्वम् अभयत्वम् इत्येतत् सर्वं परमात्मलिङ्गं श्रुतौ असकृत् श्रूयेते। तथा परमेश्वरानुरूपम् एतत् अक्षिस्थानं। तथा हि इत्युक्ते अक्षिस्थानं यद् वर्तते अक्षिणि विद्यते इति उपदेशस्तु परमेश्वरग्रहणे अनुगुणः इति वदति। कथमित्युक्ते यथा हि परमेश्वरः सर्वदोषैरलिप्तः अपहतपाप्मत्वादिश्रवणात् तथा अक्षिस्थानं सर्वलेपरहितम् उपदिष्टम्। अत्र अयं विशेषः इदं द्रष्टव्यं। पुनः पश्यतु, विषयवाक्यस्य अर्थः मया पूर्णतया नोक्तः। विषयवाक्यं पुनः पश्यतु। य एषोऽक्षिणि पुरुषो दृश्यते एष आत्मेति होवाच एतद् अमृतम् अभयम् एतद् ब्रह्मेति। एवञ्च विषयवाक्यस्य अन्ते अमृतत्वम् अभयत्वम् एतत् द्वयं वर्तते। ब्रह्मा इति च स्वशब्देन निर्देशश्च वर्तते विषयवाक्यस्य अन्ते। तावन्मात्रं न, यद्यप्यस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एव गच्छति इत्यस्ति। अस्य अर्थः कः? यद्यप्यस्मिन् अस्मिन् चक्षुषि इत्यर्थः अक्षिणि सर्पिर्वा उदकं वा सिञ्चति। सर्पिः इत्युक्ते आज्यम्, उदकं जलं यदि स्थापयति तर्हि तत्र तिष्ठति वा? एवं न तिष्ठति। वर्त्मनि एव गच्छति। मध्ये न तिष्ठति, वर्त्मनि पार्श्वं प्रति गच्छति। वर्त्मनि एव गच्छति। वर्त्मद्वयं, वर्त्मनि द्विवचनं, द्वितीयाद्विवचनं, वर्त्मनि प्रति गच्छति। एतत् किमर्थम् उक्तम् इत्युक्ते इदम् असङ्गत्वसूचनाय अर्थवादः अयम् अर्थवादः। अस्य अर्थवादस्य किं कथं स्तुतिपरत्वम् इत्युक्ते यतः अयम् अस्मिन् अक्षिणि असङ्गः परमात्मा वर्तते तद्बलादेव एतत् सर्पिर्वा उदकं वा तत्र प्रक्षिप्यमाणं तत्र न तिष्ठति, एवं पार्श्वे गच्छति इति अर्थवादः। ज्ञायते खलु? तस्य स्वभावः तावदेव, परन्तु तं स्वभावं श्रुतिः एवं रूपेण कीर्तयति। एवञ्च असङ्गत्वं सूच्यते अनेन। असङ्गत्वम् आदाय एव इयं स्तुतिः योज्यते। तर्हि यतः तत्र अक्षिणि असङ्गः परमात्मा सन्निहितो वर्तते, अत एव तत्र सर्पिर्वा उदकं वा सिञ्चति तत्र लेपं न प्राप्नोति, एवं गच्छति। यथा पुष्करपलाशः आपो न श्लिष्यन्ते इत्युच्यते खलु, तद्वदेव। तस्मात् तदादाय इदानीं सिद्धान्ती वदति। यतः एवम् अर्थवादो वर्तते, अनेन किं सूच्यते इत्युक्ते सर्वलेपरहितत्वम् उपदिष्टम्। सर्वलेपरहितम् अक्षिस्थानं सर्वलेपरहितम् उपदिष्टं वर्तते। तत् परमात्मनः युज्यते। यद्यप्यस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एव गच्छति इति श्रुतेः संयद्वामत्वादिगुणोपदेशश्च तस्मिन्नवकल्पते। एतं संयद्वाम इत्याचक्षते इति अग्रे वर्तते। संयद्वाम श्रुतिरेव तस्य अर्थं वदति। एतं संयद्वाम इत्याचक्षते एतं हि सर्वाणि वामानि अभिसंयन्ति। वामानि इत्युक्ते कर्मफलानि इत्यर्थः। कर्मफलानि सर्वाणि एतम् अभिसंयन्ति। अत्र रत्नप्रभायां वामानि कर्मफलानि एतम् अक्षिपुरुषम् अभिलक्ष्य संयन्ति उत्पद्यन्ते। सर्वफलोदयहेतुः इत्यर्थः। कर्मणां फलानि परमात्मसम्बन्धादेव उत्पद्यन्ते। परमात्मा यदि कर्मफलानि न नियमयेत् तर्हि कर्मफलानि अस्माकं न प्राप्येरन् इत्यभिप्रायेण सर्वफलकर्मफल उदयहेतुः कर्मफलोदयं प्रति हेतुः।
कर्मणां फलोदयं प्रत्यपि अयमेव हेतुः फलप्राप्तौ अपि अयमेव हेतुः परमात्मा एव हेतुः इति अभिप्रायेण वामानि कर्मफलानि संयन्ति एदं प्रति संयन्ति एष उ एव वामनीः एष हि सर्वाणि वामानि नयति इति अग्रिमं वाक्यम् अत्रापि लोकानां फलदाता अपि तत्र पूर्वं कर्मफलानाम् उत्पत्तिरुक्ता इदानीं फलदातृत्वम् उच्यते मया द्वयं पूर्वत्र योजितं तथा मास्तु अन्यथा उक्तं मया पूर्वतनं वाक्यं संयद्वाम इत्याचक्षते इत्यत्र सर्वाणि वामानि अभिसंयन्ति कर्मफलानि उत्पद्यन्ते यद्वशात् उत्पद्यन्ते सः इति द्वितीयवाक्ये एष उ एव वामनीः एष हि सर्वाणि वामानि नयति इत्यत्र कर्मफलानां प्राप्तिहेतुः इत्यर्थः अग्रे एष उ एव भामनीः एष हि सर्वेषु लोकेषु भाति भामानि नयति इत्यर्थः भामनीः भाति एष सर्वेषु लोकेषु भाति नयति इत्युक्ते प्रापयति इत्यर्थे सर्वं लोकं प्रकाशयति अस्तु एतादृशाः गुणाः उक्ताः एते उपास्यगुणाः एवं रूपेण उपासनं कर्तव्यमिति तर्हि उपास्यगुणैः सूचितं लिङ्गं परमात्मनि अवकल्पते संयद्वामत्वादिगुणोपदेशश्च तस्मिन्नवकल्पते परमात्मनि उपपद्यन्ते इति च अतः उपपत्तेः उक्तानां गुणानाम् उपपत्तेः अन्तरः परमेश्वरः अक्षिणि उपास्यत्वेन निर्दिष्टः परमेश्वर एव अग्रिमं सूत्रं स्थानादिव्यपदेशाच्च स्थानादिव्यपदेशात् स्थानादि आदि पूर्वपक्षिणा अन्तरः अक्षिणि अन्तरः मध्ये उपास्यत्वेन उपदिष्टः परमेश्वर एव इति सूत्रार्थः उक्तः अग्रे स्थानादिव्यपदेशाच्च इति सूत्रमस्ति इदं कस्य खण्डनाय स्थाननिर्देशात् परमेश्वरः अत्र न ग्राह्यः इति पूर्वपक्षिणा यत् पृष्टं तस्य समाधानं स्थानादिनिर्देशात् परमेश्वरः ग्राह्यः इति कः अर्थः उच्यते कथं पुनः आकाशवत् सर्वगतस्य ब्रह्मणः अक्षि अल्पस्थानम् उपदिश्यते इति अत्रोच्यते भवेदेषा अनवकल्प्तिः यद्येतदेव एकं स्थानमस्य निर्दिष्टं भवेत् सन्धिह्यन्यान्यपि पृथिव्यादीनि स्थानान्यस्य निर्दिष्टानि यपृथिव्यां तिष्ठन् इत्यादिना इति तत्र अनेकानि स्थानानि उच्यन्ते यद्यपि वस्तुगत्या एकं स्थानं निर्दिश्यते चेदपि उपासनार्थं तद् युज्यते इति बहुवारं पूर्वमेव अनेकत्र निरूपणं कृतम् अत्र कः विशेषः इत्युक्ते इदानीम् अन्यदुच्यते एकमेव स्थानं परमेश्वरस्य उपासनार्थं निर्दिष्टं चेत् भवता कथञ्चित् प्रष्टुं शक्यते इदानीं समस्तं स्थानं श्रुत्या उपदिश्यमानं दृश्यते अनेकानि स्थानानि निर्दिश्यमानानि दृश्यन्ते एकमेव स्थानं न यद्येतदेव एकं स्थानं निर्दिष्टं भवेत् तथा नास्ति सन्तिह्यन्यान्यपि पृथिव्यादीनि स्थानान्यस्य निर्दिशति यः पृथिव्यां तिष्ठन् इत्यादिना तेषु हि चक्षुरपि निर्दिष्टं तावदेव चक्षुरेव निर्दिश्यते इति न यदि एकमेव स्थानं निर्दिश्यते तर्हि तद्बलात् परिच्छिन्नत्वं स्यात् इति भवता आपादयितुं शक्यते इदानीम् अनन्तानि स्थानानि तत्र तत्र निर्दिश्यमानानि सन्ति तेषु इदमपि एकं स्थानं तावदेव तस्मात् अत्र परमेश्वरस्य ग्रहणे कोऽपि क्लेशो नास्ति इति कश्चन नूतनांशः अत्र अस्ति तेषु हि चक्षुरपि निर्दिष्टं यश्चक्षुषि तिष्ठन् इति स्थानादिव्यपदेशात् इत्यादिग्रहणेन एतद्दर्शयति न केवलं स्थानमेव एकम् अनुचितं ब्रह्मणो इदमपि पश्यतु स्थानादिव्यपदेशात् इत्यनेन स्थानपदोत्तरम् आदिपदं वर्तते तेन इदमपि एकं सूच्यते पश्यतु स्थाननिर्देशः अनुपपन्नः इति भवता उच्यते खलु परमेश्वरस्य सर्वगतस्य स्थाननिर्देशः अनुपपन्नः
किं परमेश्वरस्य वर्णनकाले अनुपपन्नं बहु उच्यते श्रुत्या एतावदेव उच्यते वा ऐतरेये बहुचात्र चोदयितव्यम् इत्युक्तं खलु बहुत्र अनुपपन्नं पश्यामः तत्सर्वं कथं भवता योज्यते इति आपादनं कृतं किल सा युक्तिः आनीयते पश्यतु पृष्टम् इत्युक्ते अनुपपन्नं बहु उच्यते श्रुतौ तत् प्रकारान्तरेण योजनीयं तत्र सर्वत्र या उपपत्तिर्भवति सापि अत्र चिन्त्यताम् इत्यभिप्रायः स्थानादिव्यपदेशात् इत्यादिग्रहणेन एतद्दर्शयति न केवलं स्थानमेव एकम् अनुचितं ब्रह्मणो निर्दिश्यमानं दृश्यते किं तर्हि नामरूपम् एवं जातीयकमपि अनामरूपस्य ब्रह्मणः अनुचितं निर्दिश्यमानं दृश्यते तस्य उदिति नाम रूपं हिरण्यश्मश्रुः इत्यादि इदं सर्वं परमात्मना अनुचितमेव किं स्वरूपान्तर्गतं वा नास्ति तर्हि इदं सर्वं कथं भवता योज्यते मायामयत्वात् तत्रापि योज्यतां तर्हि इति एवम् आशयः अयं नूतनांशः अन्यत्र सूत्रे नोक्तः तस्य उदिति नाम हिरण्यश्मश्रुः इत्यादि निर्गुणमपि सद्ब्रह्म नामरूपगतैर्गुणैः सगुणम् उपासनार्थं तत्र तत्र उपदिश्यते इत्येतदप्युक्तमेव बहुवारम् उक्तमेव सर्वगतस्यापि ब्रह्मणः उपलब्ध्यर्थं स्थानविशेषो न विरुध्यते सालग्रामे इव विष्णोः इत्येतदपि उक्तमेव सर्वम् उक्तमेव पुनः वक्तव्यं नास्ति शरीरमात्रं इष्टापत्तिः वा परमात्मनः परिच्छिन्नत्वे इष्टापत्तिः इति वक्तुं शक्यते वा उपासनार्थम् उपदिश्यते इति एतावता परिच्छिन्नत्वम् आयाति इति न परिच्छिन्नत्वं भवतु इत्युक्ते इष्टापत्तिः इति न वक्तव्यं परमात्मनः परिच्छिन्नत्वं भवतु तर्हि नास्ति एव अतः किं वक्तव्यं परिच्छिन्नत्वं भवतु इष्टापत्तिः एवं समाधानं न वक्तव्यं परिच्छिन्नत्वेन अपरिच्छिन्नस्य उपदेशः भवतु इष्टापत्तिः उपासनार्थम् अपरिच्छिन्नस्य परिच्छिन्नत्वेन कल्पनं भवतु तत्र इष्टापत्तिरेव परिच्छिन्नत्वं भवतु इत्युक्ते इष्टापत्तिर्न वक्तव्या एतावता एतत् जातम् इतः परम् अस्य अग्रिमसूत्रं सुखविशिष्टाभिधानादेव च इति एतत् पठनीयं चेत् प्रकरणं पठनीयम् अपि च नैवात्र विवदितव्यं किं ब्रह्म अस्मिन् वाक्ये अभिधीयते न वा इति इत्युक्त्वा प्रकरणमिदं ब्रह्मणः इति ब्रह्मप्रकरणत्वं कथम् इत्येतं निरूपणं कर्तव्यम् एतदर्थम् आख्यायिका पठनीया अतः अद्य भाष्यम् एतावता त्यज्यते आख्यायिकां स्वीकरोमि तत् पठामि वेगेन तत् पठित्वा एव अग्रे पाठयितुं शक्यते अन्यथा अत्र अर्थबोधो न भवति अत्र चतुर्थे अध्याये दशमः खण्डः स्वीकर्तव्यः चतुर्थे अध्याये दशमः खण्डः किञ्चित् पृष्ठतः इतोपि दृश्यताम् ततः आरभ्य इयम् आख्यायिका आरभ्यते विषयवाक्यं किञ्चित् अग्रे आगच्छति विषयवाक्यं कुत्र आगच्छति इत्युक्ते दशमे किञ्चित् अग्रिमखण्डे आगच्छति पञ्चदशे खण्डे आगच्छति पञ्चदशे खण्डे दशमखण्डम् आरभ्य आख्यायिका आरभ्यते इदानीम् अहं वेगेन अर्थं वदामि उपकोसलो वै कामलायनः सत्यकामे जाबाले ब्रह्मचर्यम् उवास सत्यकामः जाबालः तस्य गुरुः कस्य उपकोसलस्य तस्य निकटे अयं ब्रह्मचर्यं स्वीकरोति अध्ययनाय तस्य 12 वर्षाणि अग्नीन् परिचचार तस्य अग्नयः वर्तन्ते 3 अग्नयः तान् अग्नीन्
द्वादशवर्षपर्यन्तं सः परिचर्यां कृतवान्। सः स्म अन्यान् अन्तेवासिनः समावर्तयन् तगुंह स्म एव न समावर्तयति। अस्य अन्यान् शिष्यान् सः समावर्तयति गुरुः सत्यकामः जाबालः, अमुं न समावर्तयति। न समावर्तयति इत्यस्य अर्थः कः? विद्योपदेशं न परिसमापयति इति, अध्यापनं न समापयति। आश्रमान्तरं गुरुकुलं त्यक्त्वा गन्तव्यं खलु, न इमं न त्यजति, विद्योपदेशं न परिसमापयति इत्यर्थः। तत्र किमपि न पाठयति इति विवक्षा नास्ति। एकम् अत्र कथम् अन्ते आगच्छति, उपासनम् उपदिश्यते अन्ते, तदुपासनम् उपदिश्यैव परिसमापनीयमस्ति, तत् एतावता न समापयति। अतः सः तत्रैव तिष्ठन् वर्तते। तं जाया उवाच, तं गुरुं जाया उवाच, तस्य पत्नी गुरुपत्नी उवाच, तप्तो ब्रह्मचारी कुशलम् अग्नीन् परिचचारीत् मा त्वा अग्नयः परिप्रवोचन् प्रब्रूह्यस्मै इति। एवमर्थः, तप्तो ब्रह्मचारी, अयं ब्रह्मचारी तप्तः दुःखितः वर्तते। भवता तस्य उपदेशं न परिसमाप्तं, उपदेशः एतावता न परिसमाप्यते इति सः तप्तो वर्तते। तप्तो ब्रह्मचारी कुशलम् अग्नीन् परिचचारीत्, नैपुण्येन तव सेवां कृतवान् अस्ति एतावत्पर्यन्तं, त्वं तु तस्मै न उपदिशति। मा त्वा अग्नयः परिप्रवोचत्, परिप्रवोचन्, प्रवोचत् इति न प्रवोचन्, त्वम् इतः परमपि तस्मै उपदेशं न परिसमापयति, तव उपरि अग्नीनां शापो भविष्यति। त्वाम् अग्नयः मा परिप्रवोचन्, परिप्रवोचन् नाम अग्नयः तेन सेविताः अग्नयः वर्तन्ते खलु, अग्नयः, अग्नीनां तव उपरि कोपो भविष्यति इतः परं, यदि त्वया उपदेशो न क्रियेत इति एवं पत्नी वदति। मा त्वा अग्नयः परिप्रवोचन्, अतः किं करोतु, एतादृश इदं मास्तु, प्रब्रूह्यस्मै, अस्मै प्रब्रूहि, तस्मैः, एतत् पत्नी उपदिष्टवती, अनेन श्रुतं वा न श्रुतं, तस्मैः अप्रोच्यैव प्रवासान् चक्रे, यद् उपदेष्टव्यम् अन्ते तद् अनुपदिश्यैव सः प्रवासाय गतः। परिप्रवोचन् इत्यस्ति खलु, निन्दा इत्यर्थः। मा परिप्रवोचन्, अग्नयः, अनेन परिचरिताः अग्नयः त्वां न मा निन्देयुः, मा निन्देयुः इति पत्नी वदति। अतः उपदेशः कर्तव्यः इति। पत्न्याः वाक्यं न श्रुतं, सः गतवान्। सः व्याधिना अनशितुं दध्रे, इदानीं सः इत्युक्ते उपकोसलः, उपकोसलः व्याधिना, व्याधिना इत्युक्ते मनक्लेशवशात् इत्यर्थः। अनशितुं दध्रे, अशनं न करिष्यामि, भक्षणं न करिष्यामि इति निश्चितवान्, दध्रे निर्णयं कृतवान्। तम् आचार्यजाया उवाच, आचार्यपत्नी तम् उवाच, ब्रह्मचारिन् अशान किन्तु किं नु नाश्नासि, भोजनं वा कुरु, किमर्थम् आसनं न करोषि। सः उवाच, इदानीम् उपकोसलः उवाच, बहवः इमे अस्मिन् पुरुषे कामाः नानात्ययाः, व्याधिभिः परिपूर्णः अस्मि, न अशिष्यामि इति। अयमर्थः, अस्मिन् पुरुषे इत्युक्ते मयि, बहवः इमे कामाः नानात्ययाः वर्तन्ते, मम अनेकविधाः इच्छाः वर्तन्ते, नानात्ययाः, इदं कठोपनिषदपि आगतं, नानात्ययाः कामाः, बहुविधाः अनेकगतयः कामाः मम वर्तन्ते इत्येव, मम कामाः अनेके वर्तन्ते, तस्य उपदेशं
समाप्यैव मया तद् श्रुत्वा कामानां सफलीकरणं कर्तव्यम्, इतः गन्तव्यं। तस्य उपदेशः यावत्पर्यन्तं न समाप्यते मम इच्छापूर्तिः न भवति। अस्मिन् हि इमे बहवः कामाः नानात्ययाः वर्तन्ते, अतः तेषां कामानां परिपूर्त्यर्थम् उपायो न लब्धः इति कृत्वा व्याधिभिः परिपूर्णः, खेदेन अहं परिपूर्णः, खेदैः परिपूर्णः अस्मि, न अशिष्यामि इति सः उक्तवान्। अथः अग्नयः समूदिरे। इदानीम् एतादृशीम् अस्य स्थितिं दृष्ट्वा अग्नयः समूदिरे, कथा खलु, अग्नयः इदानीं तत्र अवोचन्, सम् ऊदिरे, अवोचन् इत्यर्थः। अग्नयः उक्तवन्तः, तेन परिचरिताः अग्नयः भवन्ति खलु, ते उक्तवन्तः तप्तो ब्रह्मचारी कुशलं न पर्यचारीत् हन्त अस्मै प्रब्रवाम इति। अग्नयः परस्परं निर्णयं कृत्वा वयमेव अस्य उपदेशं करिष्यामः। यतः अस्माकं खलु परिचर्यां सः कृतवान्, तस्मात् प्रब्रवाम, वयमेव अस्मै उपदेशं करिष्यामः। तस्मै होचुः। इदानीं यत् उपासनम् उपदेष्टव्यमस्ति तद् अग्नयः ऊचुः। उपासनविधायकं वाक्यं प्राणो ब्रह्म कं ब्रह्म खं ब्रह्मेति इति उपासनम् उपदिष्टं। प्राणो अस्य कः अर्थः इति तु पश्चात् पठिष्यामः। इदानीं किमपि उपदिष्टमस्ति एतैः अग्निभिः, प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इति। इदं ब्रह्मोपासनम्। अस्य वाक्यस्य अपेक्षा अस्माकं वर्तते अत्र निर्णयाय। प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इति एकम् उपासनम् उपदिष्टम्। इदं वस्तुगत्या ब्रह्मोपासनम् इति अवगन्तव्यं। तद् इदानीम् अर्थविचारः पश्चात् वयं करिष्यामः, अर्थविचारं पश्चात् करिष्यामः। इदानीं कथा ज्ञाता खलु, अग्नयः एकम् उपासनम् उपदिष्टवन्तः। प्राणो ब्रह्म खं ब्रह्म कं ब्रह्म खं ब्रह्म इति उक्तवन्तः। सः उवाच। इदानीम् उपासनस्वरूपनिष्कर्षाय सः उपकोसलः पृच्छति। सः उवाच विजानाम्यहं यत् प्राणो ब्रह्म इति अहं विजानामि। प्राणो ब्रह्म इति तस्य तेन अवगतं, तत् कथम् अवगतम् इति न ज्ञायते। प्राणो ब्रह्म इति तु अहम् अवगतवान्, कं च तु खं च न विजानामि। कं च कं ब्रह्म खं ब्रह्म इति किमुक्तम् इति अहं न अवगच्छामि इति। इत्युक्ते प्राणो ब्रह्म इति प्राणे ब्रह्मतादात्म्यदृष्टिः कर्तव्या इति उपदिष्टम् इति अयम् अवगतवान्। कं ब्रह्म खं ब्रह्म इति तु न विजानामि इति तेह ऊचुः। ते उक्तवन्तः, अग्नयः स्पष्टीकृतवन्तः। किं स्पष्टीकृतवन्तः? यद्वाव कं तदेव खं, यदेव खं तदेव कम् इति स्पष्टं जातं खलु इति। प्राणं च अस्मै तदा तद् आकाशं च ऊचुः। प्राणं च ऊचुः, आकाशं च ऊचुः। समाप्तम्। इदानीं शिष्येणापि अवगतं, गुरुणा अपि उपासनं सम्यक् उपदिष्टम्। एतद्विषये चर्चा पश्चात् भवतु। इदानीं उपदेशः समाप्तः। तावन्मात्रं न। इदानीं सारांशः एतावानेव। अत्र ब्रह्मोपासनम् उपदिष्टमस्ति। इतः परं तावन्मात्रं न, इतोपि एक्स्ट्रा किञ्चित् उपासनम् उपदिश्यते। अतः एनं गार्हपत्यः अनुशशास। इत्युक्ते ब्रह्मोपासनानन्तरम् अग्निविद्या अपि उपदिश्यते। अग्नि उपासनमपि उपदिष्टं। न केवलं ब्रह्मोपासनम् उपदिश्य अनन्तरम् अग्निविद्या अपि उपदिश्यते। अग्निविद्या इत्युक्ते गार्हपत्योपासनं, प्रत्येकम् अग्नित्रयस्यापि उपासनम्। एकैकोपि अग्नयः पूर्वं यदुपासनम् उपदिष्टम्, त्रयोपि अग्नयः मिलित्वा ब्रह्मोपासनम् उपदिष्टवन्तः। अस्य कामपूर्त्यर्थम्, अभिलषितार्थसिद्ध्यर्थं ब्रह्मोपासनम् उपदिष्टवन्तः। तावन्मात्रं न, एनं गार्हपत्यः अनुशशास पृथिव्यग्निः अन्नमादित्यः इति। अस्य विषये महान् विचारो मास्तु। अग्निविद्या उपदिष्टा तावदेव। गार्हपत्याग्निसम्बन्धि किञ्चित् उपासनम् उपदिशति, फलञ्च उपदिशति। अतः एनं गार्हपत्यः अनुशशास पृथिव्यग्निरन्नम् आदित्यः इति। य एषः आदित्ये पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मीति। स य एतदेवं विद्वान् उपास्ते फलं वदति।
एवं विद्वान् यः उपास्ते अपहते पापकृत्याम् अपहते इत्युक्ते नाशयति इत्यर्थः पापकृत्यां नाशयति लोकी भवति लोकवान् भवति इत्यर्थः लोकं प्राप्नोति लोकी भवति सर्वम् आयुरेति यावत् आयुः वर्तते तत् पूर्णम् आयुः प्राप्नोति ज्योक् जीवति ज्योक् इत्युक्ते चिरकालं सम्यक् जीवति इत्यर्थे ज्योक् जीवति न अस्य अवरपुरुषाः क्षीयन्ते अस्य अवरपुरुषाः पश्चात्तनाः अस्य कुले ये भवन्ति ते न क्षीयन्ते वयं तं भुञ्जामो अस्मिंश्च लोके अमुष्मिश्च य एतदेवं विद्वान् उपास्ते परिपालयामः वयं तं परिपालयामः वयं तं परिपालयामः यम् उपासकं वयमेव परिपालयामः अस्मिन् लोके अमुष्मिश्च एतदेवं विद्वान् उपास्ते इति उपासनस्य फलमुक्तं जातम् इतः परं तुल्यम् इदानीं कः उपदेशं कृतवान् गार्हपत्यः इतः परम् अन्वाहार्यपचनः दाक्षिणाग्निः आगच्छति अतः एनम् अन्वाहार्यपचनः अनुशिशास आपो दिशो नक्षत्राणि चन्द्रमाः इति उपासनं विधीयते एष इदम् अस्माकम् एतादृशं परिचितमस्ति एवं तादात्म्य उपासनं य एषश्चन्द्रमसि पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मि इति य एवं विद्वान् उपास्ते अपहते पापकृत्यां लोकी भवति सर्वमायुरेति जोग्जीवति सर्वं तुल्यं पुनः न पठामि तुल्यम् अथः एनम् आहवनीयः अनुशिशास अग्रिमे खण्डे प्राणः आकाशो द्यौर्विद्युदिति एष विद्युति पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मि इति य एवम् एतदेवं विद्वान् उपास्ते अपहते पापकृत्यां लोकी भवति सर्वमायुरेति तुल्यम् एवं विद्युति अहमस्मि इति चिन्तनीयम् एतत् तादात्म्यदृष्टिः कर्तव्या एवं रीत्या जातम् इदानीम् एतावता किं कथा कथं कियत्पर्यन्तं गता इत्युक्ते ब्रह्मोपासनम् उपदिष्टं मिलित्वा प्रत्येकं तत्तत्सम्बन्धी उपासनानि च उक्तानि वर्तन्ते अयं च उपासनं श्रुत्वा तृप्तो जातः उपकोसलः तृप्तो जातः इदानीं चतुर्दशखण्डे तेह ऊचुः अग्नयः ऊचुः उपासनम् उपदिश्य अग्नयः ऊचुः उपकोसल एषा सौम्यते अस्मद्विद्या आत्मविद्या च इति इदानीं या अस्माभिरुपदिष्टा विद्या सा अस्मद्विद्या आत्मविद्या च एतादृशवाक्यानि अस्माकम् अग्रे निरूपणाय अपेक्षन्ते आत्मविद्यापि अस्माभिरुपदिष्टा अस्मद्विद्या च उपदिष्टा स्पष्टं आचार्यस्तु ते गतिं वक्ता इति आचार्यस्तु ते गतिं वक्ता आचार्यस्य कार्यं किञ्चित् अवशिष्यते आचार्यः किं वदिष्यति गतिं वक्ता उपासनेन प्राप्तव्यस्य फलस्य मार्गम् आचार्यः उपदेक्ष्यति इति वर्तते तत् किमर्थम् उपदेष्टव्यम् इत्युक्ते अत्र ब्रह्मोपासनमपि उक्तं किल ब्रह्मोपासनेन कुत्र गन्तव्यं ब्रह्मलोकं प्रति गन्तव्यमस्ति तत्र ब्रह्मलोकस्य गतिः अर्चिरादिगतिः इत्युच्यते किल सा गतिः इदानीम् आचार्येण उपदेक्ष्यते सा गतिः किमर्थम् उपदेष्टव्या तद् ज्ञात्वा गच्छति वा इत्युक्ते तथा न गतिरपि चिन्तनीयत्वेन उपदिशति गत्युपदेशः किमर्थम् इति विचारो वर्तते न तदेव उपासनायां गतिचिन्तनमपि उपासने अन्तर्भवति आम् आम् मार्गोऽपि उपास्यः गच्छति इति गच्छति इति वस्तुस्थितिः किमर्थं वक्तव्या इति व्यर्थं भविष्यति किमर्थं तर्हि किमर्थम् इति वक्तव्यं यतः ब्रह्मलोकं गच्छति इत्युच्यते चेत् फलनिर्देशो जातः ब्रह्मलोकं गच्छति इत्युच्यते चेत् फलनिर्देशो जातः केन मार्गेण गच्छति इति अस्य ज्ञानं किमर्थं यतः अस्माकं तु मार्गोपदेशः अपेक्ष्यते अत्र गन्तव्यं कथं गन्तव्यम् इति ज्ञात्वा खलु वयं गच्छामः तद् मार्गचिह्नानि किमर्थम् उपदेष्टव्यानि इत्युक्ते ज्ञात्वा गन्तव्यमिति
यदि सारथिना नीयते तर्हि अस्माकं मार्गोपदेशो नापेक्षते। सारथिस्थाने देवताः सन्ति। अस्मिन् विषये एकम् अधिकरणमेव अस्ति मार्गोपदेशस्य उपयोगः कः इति। अन्ततो गत्वा तत्रत्य निर्णयः एव मया उच्यते। सोऽपि उपासनार्थम् उपदिश्यते न तु ज्ञात्वा गमनाय। किमर्थम् अयं तु उपासकः मरणानन्तरं यदा लोकान्तरं गमिष्यति स्वयं प्रज्ञावान् न भवति दृष्ट्वा गन्तुं। तस्मात् प्रज्ञा एव तस्य न भवति। अन्याः देवताः तं नयन्ति। आतिवाहिकाः इति उच्यन्ते। आतिवाहिकास्तल्लिङ्गादि अधिकरणमेव अस्ति तत्र निर्णयः कृतः। तर्हि आतिवाहिकाः अमुं नयन्ति। अस्य स्वयं प्रज्ञा एव नास्ति। तस्मात् मार्गोपदेशस्तु अस्य कृते नोपयुज्यते इति कृत्वा मार्गस्यापि चिन्तनार्थमेव उपदेशः इत्यत्र लिङ्गं वर्तते। चिन्तनार्थमेव उपदेशः इत्यादि निर्णीतं। तथा च सोऽपि उपासनायाम् अन्तर्भवति चेत् तदिदानीं नोपदिष्टं किल। इत्युक्ते उपासनम् आचार्येणैव पूरणीयं। तत् किमर्थं सर्वं भाष्यकारेण उच्यते अत्र। तत्र आचार्यस्यैव कार्यमिदं खलु उपदेशः, न तु अग्नीनां कार्यं। तस्मात् उपासनस्य किम् उपदेशपूरणम् एवम् उपदेशपूरणं तेन कर्तव्यं। सः तत् करिष्यति अवश्यम् इति वदति। आचार्यस्तु ते गतिं वक्ता इति। इदानीं समाप्तं। इदं रङ्गं समाप्तम्। इदानीम् आचार्यः आगच्छन्नस्ति। आजगामः अस्य आचार्यः। इदानीम् आचार्यः प्रवासार्थं गतः इदानीम् आगच्छन्नस्ति। तम् आचार्यः अभ्युवाद। तम् उपकोसलम् आचार्यः अभ्युवाद इत्युक्ते उच्चैः आहूतवान्। उपकोसला इति प्लुतं वर्तते। प्लुतः उपकोसला दूरात् धूते प्लुतः अस्ति। उपकोसला इति अभ्युवाद। भगवः इति सः भगवः इति प्रत्युत्तरं दत्तवान्। इति प्रतिशुश्राव प्रत्युत्तरं दत्तवान्। तदानीम् आचार्यः वदति ब्रह्मविदैव सौम्यते मुखं भाति। ब्रह्मोपासकस्य इव तव मुखं शोभते। को नु त्वा अनुशशास इदम् अनयोः नाटकमिति भाति। को नु त्वा अनुशशास त्वां कः उपदिष्टवान्। को नु माम् इदानीं सः उत्तरं वदति। को नु माम् अनुशिष्यात् भोः इति। मां कः उपदेक्ष्यति इति अयं वदति। भवान् तु गतवान्, मां कः उपदेक्ष्यति। को नु मा अनुशिष्यात् भोः इति। इह आपेव निह्नुते। इहापेव निह्नुते। तत् उपसर्गः अन्यत्र गतः। अपनिह्नुते इव। इमे नूनम् ईदृशाः अन्यादृशाः इति इह अग्नीन् अभ्युदे। किन्नु सौम्य किल ते वोचन्निति। इमे नूनम् अत्र पङ्क्ति अर्थयोजने क्लेशः। एवं वदति मध्ये मध्ये सम्भाषणमिदं। को नु मा अनुशिष्यात् भोः इति। अयम् उपकोसलः वदति मां कः अनुशिष्यात्। भवान् तु गतवान्, मम उपदेशं कः कुर्यात् इति। इह अपेव निह्नुते इति अपनिह्नुते इव। सः किम् उपहासं कुर्वन्निव, गुरोः उपहासं कुर्वन्निव सः उवाच। उपहासं करोति इति न, अपनिह्नवं करोति इव सः उवाच। इमे नूनम् ईदृशाः अन्यादृशाः इति ह अग्नीन् अभ्युदे। अग्नीन् अभ्युदे इत्युक्ते अग्नीन् प्रदर्शितवान् सः। अग्नीन् प्रदर्शितवान्। इमे एव मां मम सकाशे इमे एव वर्तन्ते। इमे एव माम् उपदिष्टवन्तः। कीदृशाः? ईदृशाः। पूर्वम् अन्यादृशाः अग्नयः, इदानीम् ईदृशाः। इत्युक्ते पूर्वम् अन्यादृशाः अग्नयः आसन्, मां न उपदिष्टवन्तः। इदानीम् ईदृशाः सन्तः माम् उपदिष्टवन्तः। किन्नु सौम्य किल ते वोचन्निति। तदानीम् आचार्यः पृच्छति।
न न न तथा न न तद् जातम् इह अपेव निह्न इति इह अपेव निह्नते तद् जातं तत् निन्नुते निन्नते निन्नुते तत् समाप्तं अग्रिमं वाक्यमिदम् इमे नूनम् इमे एव उपदिष्टवन्तः अग्नयः मे पूर्वम् अन्यादृशाः इदानीम् ईदृशाः वर्तन्ते पूर्वम् एतावत्पर्यन्तम् इमेपि न उपदिष्टवन्तः इदानीं मम विषये कारुण्यात् इमे उपदिष्टवन्तः इति जातं किन्तु सौम्य किल ते ओचन् इति आचार्यः पृच्छति किं ते उपदिष्टवन्तः इति इदमिति प्रतिजज्ञे लोकान् वाव किल ते इदमिति इदं यदुपदिष्टं तद् अनूद्य श्रावितं यद् अग्निभिः उपदिष्टम् इदमेव इति इदमिति प्रतिजज्ञे उपनिषदां भाषा शैली ज्ञातव्या इदमिति प्रतिजज्ञे इदमेव उपदिष्टवन्तः इति अग्निभिः यदुपदिष्टं तेन अनूद्य श्रावितं प्रतिजज्ञे इदानीं गुरुः वदति लोकान् वाव किल सौम्य ते वोचन् अहं तु ते तद्वक्ष्यामि यथा पुष्करपलाशः आपो न श्लिष्यन्ते एवं विधि पापं कर्म न श्लिष्यते इति इदानीम् आचार्यः किं वदति भोः ते लोकान् उपदिष्टवन्तः लोकान् वाव किल ते सौम्यते अवोचन् अग्नयः तव कृते किम् उपासनम् उपदिष्टवन्तः इत्युक्ते लोकान् उपदिष्टवन्तः इत्युक्ते सामग्र्येण समग्रम् उपासनं ते न बोधितवन्तः इति तात्पर्यं भाष्यं कथमस्ति न स्मर्यते भाष्यं लोकान् इत्यस्ति कथम् इमे अग्नयः मया परिचरिताः उक्तवन्तः नूनं यतः त्वां दृष्ट्वा वेपमाना इति ईदृशाः दृश्यन्ते पूर्वम् अन्यादृशाः सन्तः इति इह अग्नीन् अभ्यूदे उक्तवान् किन्तु सौम्य किल ते तुभ्यम् अवोचन् अग्नयः इति पृष्टः इत्येवम् इदम् उक्तवन्तः इत्येवं प्रतिजज्ञे प्रतिज्ञातवान् प्रतीकमात्रं किञ्चित् न सर्वं यथोक्तम् अग्निरुपवचत् यतः अत्र अस्ति भाष्यं यतः आह आचार्यः लोकान् वाव पृथिव्यादीन् हे सौम्य किल ते वोचन् न ब्रह्मसाकल्येन तत्र अग्निविद्या उपदिष्टा खलु तत्र लोकसम्बन्धी अग्निविद्या लोकान् तत्र पृथिवी अग्निः एवं किमपि उपदिष्टमस्ति तत् तादात्म्य उपदेशः उपासनार्थं कृतः अस्ति ब्रह्मोपदेशोपि कृतः खलु ब्रह्मविद्या ब्रह्मोपासनमपि उपदिष्टं परन्तु साकल्येन नोपदिष्टम् इति तात्पर्यं ब्रह्मसाकल्येन नोपदिष्टम् अहं तु ते तुभ्यं तद्ब्रह्म यदिच्छसि त्वं श्रोतुं वक्ष्यामि ब्रह्मोपासनं किल त्वम् इच्छसि तदहं वक्ष्यामि शृणु यस्य मया उच्यमानस्य ब्रह्मणः ज्ञानमाहात्म्यम् उपासनस्य माहात्म्यं शृणु किं तत् यथा पुष्करपलाशः आपो न श्लिष्यन्ते एवं विधि पापं कर्म न श्लिष्यते इति एवम् उपासनं यः करोति मया वक्ष्यमाणम् उपासनं यः करोति तस्य पापकर्मसम्बन्धो न भवति इति ब्रवीतु मे भगवन्निति शिष्यस्य वाक्यं तस्मै स उवाच एतावत्पर्यन्तम् उपक्रमः इतः परम् अस्माकं विषयवाक्यम् आगच्छति य एषोक्षिणिपुरुषो दृश्यते एष आत्मेति होवाच अमृतमभयम् एतद् ब्रह्मेति तत् यद्यप्यस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एष गच्छति एव गच्छति एतं संयद्वाम इत्याचक्षते एतं हि सर्वाणि वामानि अभिसंयन्ति सर्वाण्येनं वामानि अभिसंयन्ति य एवं वेद नामकरणं कृतं संयद्वाम इत्याचक्षते किमर्थं सर्वाणि वामानि अभिसंयन्ति यः एवम् उपास्ते तस्यापि तथा विशेषो भवति अनन्तरम् एष उ एव वामनीः एष हि सर्वाणि वामानि नयति सर्वाणि वामानि नयति य एवं वेद एष उ एव भामनीः एष हि सर्वेषु लोकेषु भाति सर्वेषु लोकेषु भाति य एवं वेद एतावत्पर्यन्तमस्तु विचाराय पर्याप्तम् इतोपि किञ्चिदस्ति तस्य शेषः अत्र अद्य समापयामि इदमादाय इदानीम् इतः परं महान् विचारः भाष्ये अस्ति इमं सन्दर्भमादाय यतः वस्तुगत्या इदं सर्वं पश्यामश्चेत् अत्र ब्रह्मोपासनम् इति झटिति